ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 50तमः पाठः अथवा 50 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र वयं युष्मद् अस्मद् इति शब्दद्वयविषये समासे के विचाराः भवन्ति, के अवधेयाः अंशाः भवन्ति, तत्र ये सिद्धान्ताः तावत् आविष्कृताः, तत्रापि विशेषेण युवावौ द्विवचने इत्यत्र द्विवचने, त्वमावेकवचने इत्यत्र च एकवचने इत्यनयोः द्वयोः पदयोः द्विवचनसंज्ञकः प्रत्ययः तस्मिन् परतः अथवा एकवचनसंज्ञकः प्रत्ययः तस्मिन् परतः इति अर्थम् अस्वीकृत्य द्वित्वविशिष्टार्थवाचकौ यदा युष्मदस्मद् शब्दौ भवतः एकत्वार्थविशिष्टवाचकौ यदा युष्मदस्मद् शब्दः भवतः तदा युवावौ अपि च त्वमौ इति एतौ आदेशौ भवतः मपर्यन्तस्य इत्येतं सिद्धान्तं पुरस्कृत्य तत्र भाष्यस्य सिद्धान्ताः कारिकाचतुष्टयेन ये ग्रन्थे तावत् प्रतिपादिताः समस्यमाने द्व्येकत्ववाचिनी युष्मदस्मदि समासार्थोऽन्यसङ्ख्यश्चेत्स्तो युवावौ त्वमावपि सुजस्ङेङसु परत आदेशाः स्युः सदैव ते त्वाहौ यूयवयौ तुभ्यमह्यौ तव ममा विधि एते परत्वात् बाधन्ते युवावौ विषये स्वके त्वमावपि प्रबाधन्ते पूर्वविप्रतिषेधतः द्व्येकसङ्ख्यः समासार्थो बह्वर्थे युष्मदस्मदी तयोः अद्व्येकतार्थत्वान्न युवावौ त्वमौ जना इति श्लोकचतुष्टयस्य अनन्तरं नाम सिद्धान्तरूपस्य श्लोकचतुष्टयस्य पठनानन्तरं क्रमशः तत्र अस्माभिः उदाहरणानामपि सिद्धिः तत्र विहिता। तत्र यत्र अस्माभिः समासे एकत्वविशिष्टार्थवाचकत्वं तत्र युष्मदस्मदशब्दयोः स्वीकृतः त्वां मां वा अतिक्रान्तः इति समासार्थस्तु अन्यवाचकः तत्र अतित्वम् अतित्वाम् अतियूयम् अत्यहम् अतिमाम् अतिवयम् इति इमानि रूपाणि यदा द्वित्ववाचकत्वं तेषां स्वीकृतं तदा अतित्वम् अतिवाम् अतियूयम् अत्यहम् अत्यावाम् अतिवयम् इत्यादीनि रूपाणि यदा बह्वर्थकत्वं युष्मदस्मद् शब्दयोः स्वीकृतं तदा अतित्वम् अतियुष्मान् अतियूयम् अत्यहम् अत्यस्मान् अत्यमाम् अत्यस्माम् अतिवयम् इत्यादीनि च रूपाणि क्रमशः अस्माभिः साधितानि। स्मरणदृष्ट्या तावत् अत्र प्रथमाविभक्तेः एव रूपाणि मया पुनः अत्र उक्तानि, यद्यपि पठनवेलायां तु अस्माभिः सर्वासु अपि विभक्तिषु सर्वाणि रूपाणि तत्र विचारितानि। युवावौ द्विवचने त्वमावेकवचने इत्यनयोः सूत्रयोः मध्ये यत् या चतुस्सूत्री ताभ्यां परत्वात् युवावौ द्विवचने इत्यनयोः बाधः क्रियते त्वमावेकवचने इति तु तत्र नाम अस्माभिः क्वचित् पूर्वविप्रतिषेधः अपि आश्रितः, अतः अपेक्षितानां रूपाणां तत्र सिद्धिः कृता। ततश्च भाष्यस्य उक्तः यः सिद्धान्तः सः सिद्धान्तः अत्र सुष्ठुतया
ज्ञातुं यत्नः कृतः। यद्यपि वस्तुतः व्यवहारे नाम वर्तमाने यदि वयं लौकिकसंस्कृतस्य व्यवहारं यदि पश्यामः तर्हि एतानि सर्वाणि अपि रूपाणि व्यवहारे कदाचित् नापि श्रूयेरन् एवं किल। यतोहि तत्र तावन्तः विकल्पाः, समासस्य एतावत्यः विवक्षाः, अतः दैनिके व्यवहारे प्रसिद्धः प्रयोगः एतेषां नापि यद्यपि श्रूयेत तथापि कवीनां प्रयोगेषु अथवा तत्र संस्कृतस्य विशिष्टप्रयोगपरिपाट्याम् एतादृशाः प्रयोगाः दृश्यन्ते ये अथवा दृष्टाः ये भाष्ये कृता तेषाम् अपि अन्वाख्यानं सूत्रकारस्य वचनैः एव भवतु इति कृत्वा तत्र युवावौ द्विवचने त्वमावेकवचने इत्यत्र द्विवचने एकवचने इत्यनयोः विशिष्टार्थं पुरस्कृत्य सर्वापि सिद्धिः कृता। किमपि नूतनं वचनम् अत्र वक्तुं नापतितं। नाम सूत्रकारस्य वचनानामेव तत्र अपेक्षितार्थं स्वीकृत्य तत्र एतेषां सर्वेषां शब्दानाम् अन्वाख्यानं व्यधायि अन्वाख्यानं कृतं भवतु। मित्राणि, इतोपि युष्मदस्मदशब्दयोः यात्रा सम्पन्ना न वर्तते। अनयोः विषये अस्माभिः प्राधान्येन तु अत्रैव पठिष्यते। पुनश्च तत्तत्प्रकरणे अन्तःसम्बन्धवशात् इतोपि अस्माभिः युष्मदस्मदशब्दयोः विषये बहु किमपि पठनीयं ज्ञातव्यं वर्तते। परन्तु अतीव मुख्यः विचारः एतत् शब्दद्वयमादाय नाम कानि रूपाणि अत्र भवन्ति उभयोः सप्तसु विभक्तिषु सर्वेषु च वचनेषु समासे असमासे वा तेषां विषये तु अस्माभिः अधुना पठ्यमानमेव वर्तते। तर्हि एतावता विशेषेण केवलयोः युष्मदस्मत्शब्दयोः नाम समासरहितयोः या प्रक्रिया अस्माभिः पठिता सा प्रक्रिया तु बुद्धौ स्थापनीया एव। अधुना यः सिद्धान्ततया गौणे नाम समासार्थे भिन्नभिन्नसमासार्थे सत्यपि नाम समासे अस्य अनयोः शब्दयोः प्रवृत्त्या कस्तत्र अर्थः भवितुम् अर्हति, किं तत्र रूपं भवितुम् अर्हति इत्यपि विषयः अस्माभिः बुद्धौ स्थापनीयः। किञ्च सर्वत्र समासे इदं विधानं न इत्यपि पूर्वम् अस्माभिः उक्तमेव वर्तते। यतोहि तत्र कर्मधारयः यथा वर्तते तत्र तु तन्नाम एतादृशः विचारः एव नास्ति। यतोहि तत्र कर्मधारये सति युष्मच्छब्दस्य एव प्राधान्यं भवति। अतः केवलयुष्मदस्मत्शब्दयोः यथा रूपाणि भवन्ति तद्वत् कर्मधारये अपि भवन्ति। परमत्वं परमाहम् इत्यादीनि च यानि अस्माभिः दृष्टानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। अत्र युष्मदस्मदोः एकद्व्यर्थवाचित्वाभावात् सुजसज्ञेङ्स्भ्यः अन्यत्र मपर्यन्तस्य क्वापि न त्वमौ नापि युवावौ ङे प्रथमयोः इत्याद्यास्तु भवन्त्येव। सुजसज्ञेङ्सु तु त्वाहौ यूयवयौ तुभ्यमह्यौ तव ममौ इत्येते भवन्त्येव। तेषाम् एकद्व्यर्थविशेषनिबन्धनत्वाभावात् प्राग्वदिति केवलयुष्मद् शब्दवदित्यर्थः। अग्रे च मूले यानि तत्र रूपाणि यानि पदानि सुबन्तानि दृष्टानि यानि दत्तानि तत्र विभक्तिशः सरलतया अस्माभिः एकाम् एकां विभक्तिं गृहीत्वा तत्र रूपाणां
उच्चारणं किञ्च तद्रूपे यः यः विशेषः श्लोकचतुष्टयं पुरस्कृत्य अथवा युष्मदस्मदशब्दसम्बद्धसूत्राणि यानि अन्यानि अपि वर्तन्ते तानि च स्वीकृत्य तत्र रूपाणि सर्वाणि अपि उक्तानि। इदानीम् अग्रे विशिष्टा काचित् व्यवस्था अस्माभिः पठनीया वर्तते। तत्र भवन्तः स्मरेयुः अथवा कदाचित् व्यवहारे अस्माभिः एतादृशाः प्रयोगाः पठिताः स्युः। वयं तव इति न उच्चारयामः, ते इति वदामः। क्वचित् मम इति न कथयामः, मे इति कथयामः। क्वचित् तत्र त्वा इति प्रयोगं पश्यामः। क्वचित् नौ इति नाम आवां युवाम् इत्यस्य कृते आवाम् इत्यस्य कृते वाम् इति शृणुमः। क्वचित् आवाम् इत्यस्य कृते नौ इति शृणुमः। क्वचित् आवाम् इत्यस्य क्वचित् युवाम् इत्यस्य कृते वाम् इति शृणुमः। क्वचित् वः युष्माकम् इत्यस्य कृते वः इति शृणुमः। क्वचित् अस्माकम् इत्यस्य कृते नः इति शृणुमः। एतादृशाः प्रयोगाः बहुद्भिः श्रुताः स्युः नूनमेव। एतावत्पर्यन्तं वयम् आगताः स्मः अधीत्य यदि अथवा अधीयानाः अथवा अधीयन्तः एतावत्पर्यन्तं प्राप्ताः स्मः यदि तर्हि नूनमेव अस्माभिः एतादृशाः प्रयोगाः अस्माकं व्यवहारे श्रुताः स्युः। तादृशाः ते आदेशाः के ते मे नौ वां नः वः इति एतादृशाः सन्ति ये तत्र आदेशाः। तेषाम् आदेशानां विषये इदानीं व्यवस्था अग्रे ज्ञातव्या वर्तते। अर्थात् युष्मदस्मदसम्बद्धः एव सः विषयः भवति। तदर्थमादौ अधिकारद्वयं पठनीयं वर्तते। यतोहि यदधिकारद्वयम् अग्रे पठनीयं वर्तते तदधिकारद्वयं विना अग्रिमा व्यवस्था ज्ञातुं नैव शक्या। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 150 पाठः अपि अग्रे अधुना भवति तत्र आरब्धः। समीचीनं। तत्र प्रथमः अधिकारः वर्तते पदस्य। वयं पश्यन्तः स्मः, अष्टमाध्यायः अस्ति, तस्य प्रथमः पादः वर्तते, षोडशञ्च सूत्रं वर्तते। समीचीनं। तत्र सूत्रे एकमेव पदं वर्तते, किं पदस्य इति, तावदेव। ततश्च अग्रे एव द्वितीयः अधिकारः अत्र वर्तते, किं पदात्। एवं खलु प्रकृते एकं पदं भवति पद इति शब्दस्य अकारान्तस्य, क्षन्तव्यः अकारान्तस्य पञ्चमी विभक्तिः एकवचनं भवति। इदम् अग्रिममेव सूत्रं वर्तते, नाम तस्मिन्नेव अध्याये तस्मिन्नेव पादे पदस्य पदात्। तत्र एतत् अधिकारद्वयविषये इतः अग्रिमं यत् सूत्रं वर्तते तदपि पठित्वा अग्रे कथयिष्यति व्याख्याता। परन्तु वयम् आदौ एव तं विषयम् अत्र स्पृशामः। कथयति एवं
व्याख्याता किं कथयति तत् पश्यामः। पदस्य पदात् अनुदात्तं सर्वमपादादौ इति अग्रे सूत्रं वर्तते। अयमपि अधिकारः एव वर्तते। अस्तु अस्तु, तर्हि तृतीयम् एतम् अधिकारमपि युगपत् स्वीकृत्य एव अग्रे गच्छामः। किमस्ति? अनुदात्तं सर्वमपादादौ इत्यस्ति। प्रकृते सूत्रे अनुदात्तम् इति प्रथमं पदं भवति। तदिदं पदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। ततः सर्वम् इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। अपादादौ इति च अग्रे भवति तृतीयं पदं। तत्र पादस्य आदिः पादादिः एवं खलु। एतत् पदं नास्ति इति अवधानं कर्तव्यम्। अत्र पाद इति उक्तं वर्तते, एवं किल। पादस्य आदिः पादादिः, तस्मिन् पादादौ षष्ठी तत्पुरुषसमासः। पादस्य आदिः पादादिः, न पादादिः अपादादिः। सत्यं सत्यं सत्यम्। एवं प्रकृते षष्ठी तत्पुरुष गर्भनयि तत्पुरुषसमासः वर्तते। यतोहि निषेधः अपि दृश्यते खलु तत्र। पादस्य आदिः पादादिः, न पादादिः अपादादिः, तस्मिन् पादादौ। अतः अत्र तादृशः नञ् तत्पुरुषः वर्तते यस्य गर्भे तत्पुरुषान्तरं वर्तते, एवं खलु। यस्य गर्भे नञ् तत्पुरुषसमासान्तरं वर्तते। समीचीनम्। ततः तत्र अग्रे कथयति। व्याख्याता वस्तुतः आरम्भात् किं कथयति पुनः पश्यामः। पदस्य पदात् अनुदात्तं सर्वमपादादौ इत्यधिकृत्य इति मूले उक्तं खलु। इत्यधिकृत्य एतत्त्रयम् अधिकारसूत्रं वर्तते। अष्टाध्याय्यां युगपत् एकत्र एव पठितं वर्तते। सम्यक् कथयति। विधयो वक्ष्यन्ते इति शेषः। नाम एतदधिकारत्रयं पुरस्कृत्य तत्र इतः अग्रे अस्य अष्टमाध्यायस्य प्रथमपादस्य केचन विधयः वक्ष्यन्ते। युष्मदस्मदसम्बन्धिनश्च ते, एवं खलु। अतः तत्र एतदधिकारद्वयम् इतः परम् अस्माभिः मनसि स्थापनीयं भविष्यति। परन्तु एते अधिकाराः क्व यावत् गच्छन्तः सन्ति इत्येतस्मिन् विषये अवश्यं चर्चा भवेदेव। व्याख्याता कुर्वन्नपि अस्ति तां चर्चां। समीचीनं। तर्हि तत्र कथयति। अष्टमस्य प्रथमे पादे इमानि सूत्राणि पठितानि। पाद इमानि इत्यत्र पङ्क्तौ शाकल्यलोपः अस्ति, भवन्तः जानन्ति एव। वस्तुतः सप्तमी तत्र क्व पादे इति। अष्टमस्य प्रथमे पादे इमानि सूत्राणि पठितानि वर्तन्ते। कथयति। तत्र पदस्य प्रथमः यः अधिकारः कृतः अत्र, एवं खलु। इत्येतत् अपदान्तस्य मूर्धन्यः इत्यतः प्रागधिक्रियते, एवं खलु। अपदान्तस्य मूर्धन्यः इति पश्यन्तु। सूत्रम् अष्टाध्यायी यदि पुरतः अस्ति तर्हि अष्टमाध्यायस्य तृतीयपादस्य 55 सूत्रं भवति। ततः प्राक्, न तु तदपि अभिव्याप्य, ततः प्राक्, तद् व्याख्यानात् लभ्यते। समीचीनं। तर्हि पदस्य सूत्रस्य अधिकारस्तु इतः अग्रे 54 सूत्रेषु भवति। अग्रे कथयति। पदात् इत्येतत्तु कुत्सने च
कुत्सने च सुप्यगोत्रादौ। इदं सूत्रम् अत्रैव पादे अष्टमाध्यायस्य प्रथमे पादे ऊननवतितमं सूत्रं भवति अथवा नवषष्टितमं सूत्रं भवति। तर्हि अयं द्वितीयः अधिकारः इतः आरभ्य कुतः आरभ्य पदात् इत्यतः आरभ्य अग्रे विद्यमानेषु अष्टषष्ट्यां सूत्रेषु उपतिष्ठते। सम्यक्। यतोहि अत्रापि इदमेव उक्तम् इत्यतः प्राक्, न तु तत्र कुत्सने च सुप्यगोत्रादौ इति अभिव्याप्य न, ततः पूर्वं। तृतीयः अधिकारः पठितः कः? अनुदात्तं सर्वमपादादौ। तत्र कथयति अनुदात्तं सर्वमपादादौ इति पदत्रयं तु आपादसमाप्तेः, नाम अष्टमाध्यायस्य प्रथमपादस्य समाप्तिं यावत् अधिक्रियते इति भाष्यादिषु स्पष्टं, नाम भाष्ये इदं स्पष्टम् उक्तं वर्तते। सम्यक्। तर्हि इतः परं पदस्य कार्याणि भवन्ति, क्वचित् पदात् कार्याणि भविष्यन्ति। पदात् इति पञ्चमी अस्ति, तस्य श्रवणं पञ्चम्याः श्रवणेन काः काः परिभाषाः तत्र उपतिष्ठन्ते इत्यपि वयं जानीमः। तत्र तस्मादित्युत्तरस्य आदेः परस्य इत्यादिकं तत्र उपस्थितं भवति। तादृशः एव अर्थः अग्रे स्वीकरिष्यते इति द्रष्टव्यं। पदस्य इत्यत्र षष्ठी अस्ति, षष्ठ्याः नियामिकाः परिभाषाः वयं जानीमः, ताः अपि बुद्धौ स्थापयामः। विशेषस्तु अग्रे द्रक्ष्यते। अनुदात्तं सर्वमपादादौ। सम्यक्। नाम तत्र तदेव अनुदात्तम् इति च सर्वम् इति च अपादादौ इति च एतत्त्रयम् अधिकृतं वेदितव्यम् आपादसमाप्तेः। नाम इतः उत्तरं यद्वक्ष्यामः अनुदात्तं सर्वम् अपादादौ इत्येवं तद्वेदितव्यम् इति काशिकायाम् उच्यते। काशिकाकारस्य इदं वैशिष्ट्यं तत्रैव सूत्रार्थं सम्यक्तया कथयति। यद्यपि एतेपि कथयन्ति, नव्याः अपि कथयन्ति, परन्तु तत्रैव न कथयन्ति। यत्र अपेक्षा भवति तत्रैव कथयन्ति। किञ्च यावदपेक्षितं भवति तावदेव कथयन्ति, अन्यथा न कथयन्ति। नाम यथा क्वचित् स्पष्टं तथा न, काशिकाकारः तथा न करोति। सः आदौ एव स्पष्टं नाम पूर्णतया कथयति। तस्य सः ग्रन्थस्य तद् ग्रन्थस्य वैशिष्ट्यम्। अस्तु, तर्हि तत्र नाम किमुक्तं तत्र, नाम सूत्रार्थः अनुदात्तं सर्वम् अपादादौ, नाम इतः अग्रे वक्ष्यामः यत्किमपि वक्ष्यामः तत्सर्वम् अनुदात्तम्, अपि च अपादादौ। पादस्य आदौ न भवेत् यत्किमपि इतः अग्रे वक्तव्यमस्ति अस्माभिः। पादस्य मध्ये एव क्वचित् कार्यं भविष्यति, आदौ न भविष्यति। एवं खलु। अपि च अनुदात्तत्वं तत्र भविष्यति इत्येवं रीत्या अत्र वेदितव्यम् इति सामान्येन सूत्रार्थः अत्र, नाम तृतीयः यः अधिकारः वर्तते तस्य चर्चा अत्रैव भवतु इति मया आवश्यकता अनुभूता, येन अग्रे वयम् इतोपि स्फुटं विवरणम् अत्र प्राप्नुयामः इत्येतस्य कृते किञ्चित् अत्र अर्थचिन्ता कृता, नाम अर्थचिन्तनं कृतम्। सम्यक्। ततः इदानीम् अग्रे विधिषु प्रवेष्टव्यम्। एतावता तु अधिकारत्रयम् अस्माभिः स्पृष्टम्। इदानीं विधयः द्रष्टव्याः। तत्र कथयति अग्रे सूत्रं वर्तते। अग्रे युष्मदस्मदोः षष्ठ्यादिविशिष्टयोरिति सूत्रं मूले पश्यामः, यत्र व्याख्यात्रा इङ्गितं कृतम्।
सूत्रं वर्तते एवं युष्मदस्मदो षष्ठी चतुर्थी द्वितीयास्थयोर्वावौ। सम्यक् पुनः वदामि युष्मदस्मदो षष्ठी चतुर्थी द्वितीयास्थयोर्वावौ इत्यस्ति। सम्यक् अत्र इदानीं पदपरिचयः अस्माभिः वर्तते प्राप्तव्यः। प्रथमं पदं भवति युष्मदस्मदोः इत्येते। अत्र पदमिदं षष्ठीविभक्तेः एकवचनान्तं नैव द्विवचनान्तं भवति। सम्यक् षष्ठी चतुर्थी द्वितीयास्थयोः इति युष्मदस्मदोः इति पदस्य विशेषणं भवति। इत्यपि पदं षष्ठ्यन्तमेव वर्तते, षष्ठीविभक्तेः द्विवचनान्तं वर्तते। वाङ् वा इत्यस्य उपरि अनुस्वारः वर्तते, वयं द्रष्टुं शक्नुवन्तः स्याम एव। वाङ् इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः द्विवचनान्तं भवति। सम्यक् कथं विग्रहः इति चेत् युष्मच्च अस्मच्च युष्मदस्मदौ इति। सम्यक् तयोः युष्मदस्मदोः इति। षष्ठी च चतुर्थी च द्वितीया च। षष्ठी चतुर्थी द्वितीयाः एवं खलु, इतरेतरयोगद्वन्द्वः आगतः। तासु तिष्ठतः तत्र षष्ठी चतुर्थी द्वितीयास्थौ उपपदसमासः भवति। तर्हि अस्मिन् पदे एकः समासः, इतरेतरयोगद्वन्द्वः दृष्टः, अपरः उपपदसमासः दृष्टः। सम्यक् ततः तावदेव षष्ठी चतुर्थी द्वितीयास्थौ तयोः, षष्ठी चतुर्थी द्वितीयास्थयोः। सम्यक् एवञ्च प्रकृते तन्नाम इतरेतरयोगद्वन्द्वगर्भोपपदसमासः, इतरेतरयोगद्वन्द्वगर्भोपपदतत्पुरुषसमासः अत्र ज्ञेयः इति अस्ति। सम्यक् द्विवचनम् अस्ति, अतः तासु तिष्ठतः। कासु तिष्ठतः? षष्ठी चतुर्थी द्वितीयासु तिष्ठतः। एवं खलु, इत्येवं रीत्या प्रकृते अस्माभिः विग्रहः ज्ञेयः भवति। एवं खलु। अन्यत् किं समस्तपदं वर्तते? वाङ्नावौ। सर्वाणि अपि पदानि अत्र समस्तपदान्येव वर्तन्ते। सम्यक् अतः तत्र वाङ्नावौ इत्यस्य कथं विग्रहः? वाम च नौ च, वां च नौ च, वाङ्नावौ। वाम इति मकारान्तता वर्तते तस्य मोनुस्वारः इत्यनेन अनुस्वारः भवति। वाङ्नावौ इति। नौ इति नाम समासं यदा कुर्मः तदा वाङ्नौ, इतरेतरयोगद्वन्द्वसमासः अत्र भवति। समासं यदा कुर्मः तदा औकारान्तस्य तत्र प्रथमाविभक्तेः द्विवचने इदं रूपं भवति। किं? वाङ्नावौ। औकारान्ताश्च शब्दाः तत्र सुनौ, ग्लौ इत्यादयः अस्माभिः पूर्वं सुष्ठुतया पठिताः। तस्य द्विवचने इदं रूपं भवति वाङ्नावौ इति। समीचीनम् इति पदपरिचयः। व्याख्याता अपि कथयन्नस्ति, षष्ठी चतुर्थी द्वितीयाभिः सह तिष्ठतः इति। अथवा षष्ठी चतुर्थी द्वितीयासु तिष्ठतः एवमपि विग्रहः भवितुम् अर्हति, परन्तु अयं विग्रहः युक्ततरः इति मम भाति। षष्ठी चतुर्थी द्वितीयाभिः सह तिष्ठतः। अत्रापि उपपदसमासः एव कल्पनीयः न करणीयः। सम्यक्। तर्हि किं कथयति? इति षष्ठी चतुर्थी द्वितीयास्थौ। सम्यक्।
तयोः इति विग्रहः। इति विग्रहः कृतः एव षष्ठ्यादिविशिष्टयोरिति यावत्। नाम तस्य अर्थः कः? नाम षष्ठ्यादिविशिष्टयोः, षष्ठ्यादयः के ये अत्र याः अत्र सूत्रे परिगणिताः, अर्थात् षष्ठी चतुर्थी द्वितीया सहितयोः, एवं खलु? कयोः? युष्मदस्मदोः। कथयति अग्रे, षष्ठी चतुर्थी द्वितीयासु परतः तिष्ठतः इति विग्रहस्तु न भवति, एवं खलु? नाम सप्तम्यन्तम् आश्रित्य षष्ठी चतुर्थी द्वितीयासु परतः तिष्ठतः ते एते ततौ इमौ षष्ठी चतुर्थी द्वितीयास्थौ तयोः, षष्ठी चतुर्थी द्वितीयास्थयोः इति विग्रहः न उच्यते। कुतः? पदस्य इत्यधिकारविरोधात्। यतोहि पदस्य कार्यं भविष्यति, न तु कस्मिंश्चित् प्रत्यये परतः प्रातिपदिकस्य कार्यं भविष्यति, न, एवं खलु? अतः प्रकृते एतादृशः विग्रहः न स्वीकर्तुं शक्यते। षष्ठी चतुर्थी द्वितीयासु परतः न, षष्ठी चतुर्थी द्वितीयासु तिष्ठतः, तत्र वस्तुतः सः विग्रहः न कर्तव्यः एव, अयुक्तः सः विग्रहः। अतः पूर्वं यः विग्रहः मया आरब्धः आसीत् टीकान्तरस्य साहाय्येन, सः दुष्टः विग्रहः अथवा तत्र दोषः अस्ति, तावदेव वस्तु। यतः युक्तिः अत्र प्रदर्श्यमाना एव वर्तते। किं? पदस्य इत्यधिकारविरोधात्। नाम अत्र अन्यथा पदस्य खलु कार्यं कर्तव्यं वर्तते, अन्यथा तत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषायाः उपस्थित्या तत्र पदस्य कार्यं न स्यात्, परन्तु आसु विभक्तिषु परतः किं लभ्येत? तत्र प्रातिपदिकं मात्रं लभ्येत। यद्यपि कासुचित् विभक्तिषु परासु पदमपि लभ्यते स्वादिषु सर्वनामस्थाने, परन्तु तत्सर्वत्र नास्ति। स्वादिषु सर्वनामस्थाने इत्यस्य चतुर्थ्यां द्विवचने बहुवचने प्रवृत्तिः स्यात्, षष्ठ्यां तु सूत्रान् नास्ति, द्वितीयायां चापि नास्ति। अतः अत्र नाम षष्ठी चतुर्थी द्वितीयाभिः सह तिष्ठतः इत्येव विग्रहः वक्तुम् उचितः इति ग्रन्थकारः कथयति, व्याख्याता कथयति, ग्रन्थकारः न व्याख्याता। अग्रे पश्यामः, अग्रे गच्छामः, किं कथयति। पदस्य इत्यनुवृत्तं हि द्विवचनेन विपरिणतम्, एवं खलु? षष्ठी चतुर्थी द्वितीयास्थयोः इत्यस्य विशेषणम्, एवं खलु? षष्ठी चतुर्थी द्वितीयास्थयोः पदयोः इति लप्स्यते, एवं खलु? अतः विभक्तिविपरिणामेन प्रकृतपदस्य इति लभ्यते। सम्यक्। अग्रे कथयति, भ्यामादौ तत्सत्त्वे अपि, एवं खलु? तदितरत्र द्वितीयादौ तदभावात् इति। नाम तद् मया अधुनैव पूर्वमपि स्मारितमासीत्। नाम भ्यामादौ तत्सत्त्वेपि, नाम पदत्वं लभ्यते एव, परन्तु इतरत्र द्वितीयादौ तु सर्वाः अपि अजादयः विभक्तयः वर्तन्ते। नाम सर्वेपि प्रत्ययाः तत्र अजादयः वर्तन्ते। अतः अजादिषु परतः तु भसौञ्ज्ञया पदसंज्ञायाः बाधः खलु भवति। अग्रे उच्यते, स्थग्रहणस्य तु प्रयोजनं मूले एव वक्ष्यते। नाम स्थग्रहणं कुतः कृतं? नाम उपपदसमासं पुरस्कृत्य द्वितीया चतुर्थी द्वितीया षष्ठी चतुर्थी द्वितीया स्थयोः इति कुतः उच्यते? तस्य तु सद्यः चर्चां न कुर्मः। ग्रन्थकारः मूले एव अग्रे विस्तरेण इदं वक्ष्यति। सम्यक्। तर्हि प्रकृते सूत्रार्थः
अस्माभिः द्रष्टव्यः वर्तते। पदात् इत्यपि अनुवर्तते इत्युक्तं खलु, तस्यापि अधिकारः वर्तते। तस्य स्फुटं श्रवणं सूत्रार्थे अत्र भविष्यति। पश्यन्तु, पदात् परयोः अपादादौ स्थितयोः, अपि च पाद इत्यनेन कः ग्राह्यः अत्र? किम् अष्टाध्याय्यः पादो वा इति चेत् न। पादव्यवहारः छन्दस्सु भवति खलु, वेदे वा लोके वा, एवं खलु। यदा यदा हि धर्मस्य इति एकः पादः, ग्लानिर्भवति भारत इति द्वितीयः पादः, एवं खलु। एवमेव तृतीयः पादः तत्र भवति, चतुर्थः अपि भवति, प्रतिपादम् 8 अक्षराणि भवन्ति। एवमेव अन्यानि अपि छन्दांसि वर्तन्ते, तेषां नाम तेषु छन्दस्सु अक्षरसङ्ख्या क्वचित् अधिका भवति, क्वचित् न्यूना भवति। अतः सः पादः अत्र ग्राह्यः। क्व अनुदात्तं सर्वम् अपादादौ। सम्यक्। तर्हि सूत्रार्थं पश्यामः। कथयति, पदात् परयोः अपादादौ स्थितयोः अनयोः, नाम किञ्चन पदमपेक्षितम् अस्माकं कृते, एवं खलु। ततः परयोः, कयोः? युष्मदस्मदोः। ततः परयोः अपादादौ स्थितयोः, नाम छन्दसु ये पादाः भवन्ति तेषां पादानाम् आदौ एतौ न स्थितौ स्याताम्। अनयोः, अनयोः नाम कयोः? युष्मदस्मच्छब्दयोः। कीदृशयोः? पदभूतयोः इत्यपि अत्र स्पष्टीकर्तव्यम्। यतोहि पदस्य इति अनुवृत्तं वर्तते, तत्र पदस्य इति विभक्तिविपरिणामेन तत्रापि द्विवचनेन षष्ठी चतुर्थी द्वितीयास्थयोः इत्यस्य विशेषणं भवति इति अस्माभिः उक्तम्। एवं खलु, षष्ठी चतुर्थी द्वितीयास्थयोः इति च विशेषणं युष्मदस्मदोः भवति। तर्हि आहत्य कः अर्थः लब्धः भवति? नाम षष्ठ्यन्तः, चतुर्थ्यन्तः, द्वितीयान्तश्च यदा भवति, कः? युष्मत्शब्दः, अस्मत्शब्दश्च, एवं खलु। तस्य स्थाने तदेव कथयति, स्थितयोः अनयोः षष्ठ्यादिविशिष्टयोः, नाम षष्ठ्यादिसहितयोः। आदिशब्देन चतुर्थी द्वितीया अपि ग्राह्या, या सूत्रे परिगणिता वर्तते। षष्ठी चतुर्थी द्वितीया विशिष्टयोः वाङ् नौ इत्यादेशौ स्तः, एवं खलु। वाङ् इति आदेशः, नौ इति च आदेशः भवतः इति आदेशः भवति। सम्यक्। तर्हि अत्र उदाहरणं किम्? उदाहरणमिदमेव वर्तते। किं? वां नौ, एवं खलु। तर्हि तत्र पश्यन्तु किमुक्तं? षष्ठी चतुर्थी द्वितीयास्थयोः इत्युक्तं। क्रमशः यदि विभक्तिक्रमं कथयामः तर्हि द्वितीयायाम् अयमादेशः भवति, चतुर्थ्याम् अयमादेशः भवति, षष्ठ्यां च अयमादेशः भवति। तत्रापि द्विवचने भवति। तर्हि एकवचने कुतः न भवति? एकवचने भवतु अथवा बहुवचने, एकवचने न भवति, बहुवचने न भवति, द्विवचने एव भवति इति तु चर्चा अत्र नास्ति खलु इति भवन्तः वदेयुः, अथवा तथा चिन्तनम् अत्र भवेत्। तादृशी चर्चा तु अत्र नास्ति खलु इति चेत् तद् युगपदेव अग्रे स्पष्टी भविष्यति। यतोहि बहुवचने किञ्चन विधानमग्रे पठिष्यते अस्माभिः, बहुवचनस्य वसनसौ। एकवचने भिन्नं विधानमस्ति, ते मया एकवचने, त्वामौ द्वितीयायाः इत्येवमपि तत्र पठिष्यते। सम्यक्। अतः अग्रिमविधानानि पठित्वा, अग्रिमाणि सूत्राणि पठित्वा अस्माकं तत्र एषा पूर्णतया स्पष्टता भविष्यति यत् वाम् इति नौ इति किमर्थं तत्र द्विवचने एव भवति, बहुवचने एकवचने च कुतो न भवति।
अपि च किं तादृशं स्थलं, किं तादृशम् उदाहरणमत्र भवितुमर्हति यत्र पदात् परतः एतौ भवतः, एवं खलु। अपि च तत्र षष्ठ्याः चतुर्थ्याः द्वितीयायाश्च प्रसङ्गः अपि भवति। तत् पद्यम् उदाहरणत्वेन अग्रे वक्ष्यते। नाम द्वित्राणि सूत्राणि अत्र युगपत् पठित्वा, त्रिचतुराणि इमानि सूत्राणि युगपत् पठित्वा तदनन्तरं श्लोकद्वयेन उदाहरणानि प्रस्तौष्यति। यतोहि पादस्य अयं विषयः वर्तते इति कृत्वा तदर्थं छन्दस्तु अपेक्षितमेव भवति। नाम श्लोकः तु कश्चन अपेक्षितः एव भवति। मन्त्रो वा भवेत् वेदस्य। सम्यक्। सद्यः अत्र बुद्धौ स्थापयामः। वां नौ एतदेव अत्र उदाहरणं भवति, यच्च वस्तुतः तत्र चतुर्थ्यां षष्ठ्यां तत्र क्रमशः युवयोः आवयोः इत्यनयोः स्थाने भवति। चतुर्थ्यां युवाभ्याम् आवाभ्याम् इत्यस्य स्थाने भवति। द्वितीयायां युवाम् आवाम् इत्यनयोः च स्थाने भवति, अथवा भवतः एतौ आदेशौ क्रमशः। सम्यक्। पद्ये उदाहरणकथनसमये वयं पुनरपि एतानि विधानानि अत्र स्मरिष्यामः, येन पूर्णतया अस्माकं तत्र स्पष्टता स्यात्। समीचीनं। ततः एकमिदं सूत्रं पठित्वा इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रे सूत्रं वर्तते बहुवचनस्य वस्मसौ इत्यस्ति। वयं पश्यन्तः स्मः, साक्षात् अग्रिममेव सूत्रं वर्तते। अपि च एकम् अवधानं कुर्वन्तु। मोतिलाल् बनारसीदास् इति प्रकाशनस्य पुस्तकं यदि भवतां हस्ते अस्ति तर्हि गतसूत्रस्य अर्थात् सद्यः एव सूत्रं यत् पठितम् अस्माभिः, युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वाङ्नामौ इति, तत्र 20-तमम् इति दृश्यते सङ्ख्याक्रमाङ्कः। 100तमः दृश्यते, 20-तमः दृश्यते, तथा नास्ति। 20तमः एव अयं क्रमाङ्कः, अथवा 20तमम् एव इदं सूत्रं भवति। क्रमशः उच्यमानानि सन्ति। पश्यन्तु, 16 पदस्य इति अस्ति, 17 सूत्रं पदात् इति अस्ति, 18 सूत्रम् अनुदात्तं सर्वमपादादौ इति अस्ति, 20 सूत्रं तत्र मध्ये एकं सूत्रं नास्ति, तत् प्रकरणान्तरे व्याख्यायेत, अथवा प्रक्रियानुरोधेन कदाचित्, नैव सद्यः अत्र नास्ति, प्रकरणान्तरे एव कदाचित् उच्येत। अस्तु, भवतु नाम। परन्तु तद् सूत्रं किम् अस्ति इति चेत्, आमन्त्रितस्य च इति अस्ति। तदपि पठिष्यते। भवतु नाम। अग्रे तत्र सूत्रमारब्धमस्ति बहुवचनस्य वस्मसौ इति। बहुवचनस्य इति पदं तत्र षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। सम्यक्। ततः वस्मसौ इति द्वितीयं पदम् अत्र भवति। पदमिदं प्रथमाविभक्तेः द्विवचनान्तं भवति। एवं खलु। वश्च नश्च, एवं रीत्या अत्र वश्च नश्च वस्मसौ एवं रीत्या विग्रहः कर्तव्यः। इतरेतरयोगद्वन्द्वसमासः अत्र वर्तते। व्याख्याता कथयति उक्तविधयोरिति। सः साक्षात् सूत्रार्थं प्रति इङ्गितं कुर्वन्नस्ति। प्रकृते तत्र सूत्रं प्रति किं किम् अनुवर्तते इति द्रष्टव्यम्। इति चेत् युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वाङ्नाभौ इत्यस्मात् सूत्रात्
तदेव युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोः इति नाम मान्नावौ इति नानुवर्तते, अन्यत् सर्वमपि अनुवर्तते इति भावः। अन्ये च ये त्रयः अधिकाराः अस्माभिः पठिताः पदस्य पदात् अनुदात्तं सर्वमपादादौ ते त्रयोऽपि अधिकाराः अत्र लभ्यन्ते। सम्यक्। अतः सूत्रार्थः भवति। व्याख्याता कथयति उक्तविधयोरिति। अग्रे कथयति षष्ठ्यादिविशिष्टयोः युष्मदस्मदोः इत्यर्थः। तर्हि सूत्रार्थं पश्यामः मूले। उक्तविधयोः अनयोः नाम उक्तः विधिः ययोः तयोः अनयोः उक्तविधि तयोः उक्तविधयोः उक्तविधयोः इति न स्यात् तर्हि उक्ताविधा इति वा वक्तव्यं तत्र। एवं खलु उक्ताविधा इति वक्तव्यं वस्तुतः। एवं किल। यतोहि उक्तविधयोः इति यदि कथयामः तर्हि तु विध्योः इति वक्तव्यं यदि बहुव्रीहिः। उक्तविधिकयोः तत्र समासान्तः यदि क्रियते उक्तविधिकयोः इति वा वक्तव्यं भवेत् मानव। भवतु नाम तर्हि तत्र अग्रे उच्यते सूत्रार्थ एव पश्यामः। उक्तविधयोः अनयोः षष्ठ्यादिबहुवचनान्तयोः वस्नसौ स्तः। पश्यन्तु बहुवचने तर्हि वस्नस् इति भविष्यति। षष्ठ्यामपि चतुर्थ्यामपि द्वितीयायामपि विभक्तिक्रमेणापि वक्तुं शक्यते। द्वितीयायामपि चतुर्थ्यामपि षष्ठ्यामपि। तत्र सूत्रनिर्माणसौकर्यदृष्ट्या सूत्रकारेण तत्र तन्नाम षष्ठी चतुर्थी द्वितीयास्थयोः इत्युक्तम्। अथवा तत्तद्विभक्तेः पूर्वम् अथवा परं गृहीतं सूत्रकारः स्वतन्त्रः, तस्य स्वकीयं शास्त्रम्। किञ्च वदन्ति विद्वांसः अष्टाध्यायीपि छन्दोबद्धः वर्तते। सूत्राणि संयोज्य यदि वयं पश्यामः तर्हि छन्दसां तत्र प्रवृत्तिः दृश्यते। यद्यपि मया एतावता तादृशम् अध्ययनं न कृतं, श्रुतम् अस्ति, द्रष्टव्यम् अस्ति इतोपि एकवारम् अत्रापि सूक्ष्मेक्षिकया। तदर्थमादौ छन्दांसि वैदिकानि वा लौकिकानि वा सुष्ठु अध्येतव्यानि भविष्यन्ति। भवतु नाम इदं कारणमपि भवितुमर्हति यत् द्वितीया आदौ न परिगणिता, षष्ठी आदौ परिगणिता, तदनन्तरं चतुर्थी, तदनन्तरं द्वितीया, व्युत्क्रमेण परिगणनं कृतं वर्तते। एवं खलु। परन्तु द्वितीयाशितातीतपतिततात्यस्थ इत्यादि तत्र क्रमे तत्र क्रमशः विभक्तयः परिगणिताः दृश्यन्ते। आदौ द्वितीया तत्पुरुषः, तदनन्तरं तृतीया तत्पुरुषः, चतुर्थी पञ्चमी षष्ठी सप्तमी एवं रीत्या। भवतु तत्र सूत्रकारः स्वतन्त्रः। तर्हि किमायातं किं ज्ञातम् एतावता नाम युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोः बहुवचने षष्ठ्यादिबहुवचनान्तयोः वस् नस् एतौ आदेशौ भवतः। एवं खलु। तर्हि तदेव षष्ठी बहुवचने वः नः इति युष्मदस्मदोः क्रमशः रूपद्वयम्। अर्थात् युष्माकम् इत्यस्य स्थाने वः, अस्माकम् इत्यस्य स्थाने नः। एवं खलु। चतुर्थ्यां बहुवचने युष्मभ्यम् अस्मभ्यम् इति भवति खलु, वः नः। द्वितीया बहुवचने युष्मान् अस्मान् इति भवति खलु, वः नः इति सिद्ध्यति। परन्तु पदात् परतः न तु पादादौ इति, तत्तु छन्दसि
नाम उदाहरणे नाम श्लोकबद्धं यदुदाहरणमस्ति तस्य उदाहरणस्य पठनवेलायाम् अग्रे अनुपदमेव स्फुटीभविष्यति। मूले तत्र उच्यते किं वान्नावोरपवादः, यतोहि वान्नावौ तु सामान्येन विहितौ, आभ्यां विशेषेण स्थल नाम आभ्यां नाम काभ्यां वस्नस् इति आभ्याम् आदेशाभ्यां स्थलविशेषः गृहीतः वर्तते। अतः स्थलविशेषे वान्नावौ अतिक्रमणं कर्तुं न शक्नुतः। कुतः? सामान्येन तौ विहितौ। सामान्येन नाम इदं वचनम् अत्रैव त्वया प्रवर्तितव्यं तथा न तत्र उक्तं। तत्र सामान्येन उक्तं भोः षष्ठी भवतु चतुर्थी भवतु द्वितीया भवतु तत्र गत्वा वान्नावौ इति भवेताम्। अतः सर्वत्र भवितुं नार्हतः युवाम् इति बहुवचनस्य वसनसौ इति सूत्रम् आगत्य कथयति। तयोः बहुवचनात् निवारणं करोति। अतः तत्र उच्यते वान्नावोः अपवादः इति। येन नाप्राप्ते यो विधिरारभ्यते सः तस्य अपवादो भवति इति वयं जानीमः एव। समीचीनम्। ततः अग्रे उच्यते सूत्रम् अस्ति, अग्रिमं पठनीयं वर्तते। इदानीम् एकवचने पुनः भिन्ना व्यवस्था वर्तते उभयोः। तदर्थं सूत्रं पठ्यते ते मयावेकवचनस्य इति। सूत्रस्य पदपरिचयः प्राप्तव्यः। ते मयौ इति एकं पदं वर्तते। प्रथमाविभक्तेः द्विवचनान्तमिदं पदं भवति। कस्य शब्दस्य? ते मे इति शब्दस्य। ते मे इति एकारान्तः शब्दः वर्तते। अजन्ताधिकारे एकारान्ताः शब्दाः अस्माभिः सुष्ठु पठिताः वर्तन्ते। सम्यक्। अतः तत्र ते मयौ इति ते मे इति एकारान्तस्य प्रथमाविभक्तेः द्विवचनान्तं पदं भवति इत्युक्तमेव। एकवचनस्य इति तु प्रथमाविभक्तेः नैव षष्ठीविभक्तेः एकवचनान्तं भवति। कथं ते मयौ इत्यत्र विग्रहः? तेश्च मेश्च ते मयौ तावदेव। प्रकृते अपि युष्मदस्मदौ षष्ठी चतुर्थी द्वितीयास्थयोर्वान्नावौ इत्यस्मात् सूत्रात् तदेव नाम तत्सूत्रं वान्नावौ इति पदवर्जम् अनुवर्तते। सम्यक्। पदात् इति अनुवर्तते, अनुदात्तं सर्वमपादादौ इति अनुवर्तते पदस्य इत्यपि। ततः तत्र कथयति अग्रे व्याख्याता षष्ठीचतुर्थ्येकवचनान्तयोः मूले सूत्रार्थं पश्यामः। उक्तविधयोः उक्ताविधाययोः तौ उक्तविधौ तयोः उक्तविधयोः अनयोः नाम युष्मदस्मदयोः षष्ठीचतुर्थ्येकवचनान्तयोः। एवं खलु? अत्र एकवचनस्य एव विषयः वर्तते। ते मे स्तः, ते मे एतौ स्तः नाम ते इति आदेशः मे इति च आदेशः भवति। षष्ठीविभक्तेः एकवचने तव तस्य स्थाने ते, अस्मत् शब्दस्य मम तस्य स्थाने मे। चतुर्थीविभक्तेः एकवचने तुभ्यं तस्य स्थाने ते, अस्मदिति शब्दस्य मह्यं तस्य स्थाने मे इत्येतौ आदेशौ स्तः। व्याख्याता कथयति अत्र द्वितीयाग्रहणं नानुवर्तते इति। द्वितीयाग्रहणमत्र न अनुवर्तते, तस्य अनुवृत्तिर्न भवति अत्र। एवं खलु? कुतः? तत्र त्वामादेशयोर्वक्ष्यमाणत्वात् इति। एवं खलु? नाम तत्र त्वाम एतदादेशद्वयम् अग्रे कथयिष्यते, अतः तस्य अनुवर्तनं न भवति, परन्तु षष्ठी चतुर्थी इत्यनयोः तु अनुवर्तनं भवत्येव। सम्यक्।
तर्हि एकवचने अत्र एषा व्यवस्था पठिता। उदाहरणानि तु सद्यः एव पद्येषु अग्रे पठिष्यन्ते। समीचीनं। परन्तु ततः पूर्वं व्याख्याता अन्यदपि कथयन्नस्ति। कथयति ते मयो इति सूत्रे तेश्च मेश्च ते मयो इति विग्रहः इति भावः इति। अयं विग्रहः अस्माभिः पूर्वं चर्चितः एव। अयमपि वान्नावोरपवादः, एवं खलु। यतोहि सामान्येन विहितौ वान्नावो, अतः तयोः अयमपि अपरः अपवादः कश्चन भवति। नाम एकवचने अपि इदानीं वान्नावो इत्यस्य अवकाशः गतः। तर्हि वान्नावो इति द्विवचने एव भवति। अधुना च अयं विषयः स्फुटः स्यात् यत् वान्नावो इति किमर्थः विषयः केवलः द्विवचनस्थ एव भवति इति भावः। समीचीनं। ततः तत्र अग्रे सूत्रं पठामः। तृतीयं सूत्रं, तृतीयं वा चतुर्थं वा, युष्मदस्मदोति एकं नाम विधायकं, बहुवचनस्य वसनसौ इति द्वितीयं, ते मया एकवचनस्य इति तृतीयं, त्वामौ द्वितीयायाः इति चतुर्थं सूत्रम् अधुना। नाम एतत् सूत्रचतुष्टयानन्तरमेव पद्योदाहरणानि वक्ष्यन्ते इति भावः। त्वामौ द्वितीयायाः प्रथमं पदं भवति त्वामौ इति। सम्यक्। प्रथमाविभक्तेः द्विवचनान्तमिदं पदं भवति। द्वितीयायाः इति तु षष्ठ्यन्तं पदं भवति, एवं खलु। तत्र त्वाश्च माश्च त्वामौ एवं रीत्या इतरेतरयोगद्वन्द्वः भवति। प्रथमाविभक्तेः द्विवचनं भवति। किं कथयति व्याख्याता? त्वाश्च माश्च इति विग्रहः एकवचनस्य इत्यनुवर्तते तदाह, एवं खलु। किञ्च युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्मानावौ तत्र अस्मात् सूत्रात् युष्मदस्मदोः इत्यस्य अनुवर्तनं भवति। सम्यक्। ते मया एकवचनस्य इत्यस्मात् सूत्रात् एकवचनस्य इत्यस्य अनुवर्तनं भवति। तत्तु व्याख्यात्रा उक्तमेव। सम्यक्। तदाह द्वितीया इत्यादिना इति। सम्यक्। सूत्रार्थं पश्यामः। द्वितीया एकवचनान्तस्य नैव एकवचनान्तयोः, कयोः? युष्मदस्मदोः। त्वाम एतौ स्तः। सम्यक्। त्वा अपि च म एतौ आदेशौ भवतः। अत्र नाम विभक्तेः श्रवणं न भवति। आदेशे विभक्तेः श्रवणं नास्ति, एवं खलु। त्वा म तावदेव अकारान्ततया एव अत्र श्रवणं भवति इति भावः। समीचीनम्। अग्रे कथयति अथ विभक्तिक्रमक्लुप्तद्वितीया चतुर्थी षष्ठी क्रमेण नाम विभक्तिक्रमः यः वर्तते तत्र क्लुप्ताः वर्तन्ते याः द्वितीया चतुर्थी षष्ठ्यः विभक्तयः तत्क्रमेण। विभक्तिक्रमक्लुप्त नाम विभक्तिक्रमे बद्धाः वर्तन्ते अथवा विभक्तिक्रमे विद्यमानाः वर्तन्ते। क्लुप्ताः नाम तत्र वर्तमानाः, तत्र विद्यमानाः वर्तन्ते अथवा विभक्तिक्रमेण तत्र वर्तन्ते। सूत्रे तु विभक्तिक्रमः नास्ति, अतः विभक्तिक्रमम् आश्रित्य द्वितीया चतुर्थी षष्ठी क्रमेण एकदविबहुवचनक्रमेण च उदाहरति। नाम एकवचनं द्विवचनं बहुवचनक्रमेण इदानीम् उदाहरणानि प्रस्तौति, एवं खलु। तत्र पद्योदाहरणमिदं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र एषः पाठः सम्पन्नः भवति। अयं पाठः 51 पाठः अत्र सम्पन्नः भवति। नमः सर्वेभ्यः श्रोतृभ्यः।